पूर्वतन वर्गे एकविंशतितमः श्लोकः पठितः। ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो माधवो मधुसूदनः। ईशानः प्राणदः प्राणो, अत्र केवलम् उच्चारणार्थं वदामि, अत्र उच्चारणं कथं भवति? ईशानः प्राणदः प्राणो, प्राणदः प्राणो इति प्रायः यूयं जानीत एतत् सर्वम्। उच्चारणम् अत्र किम् उच्यते एतादृश उच्चारणम्? प्राणः प्राणो, फलः पतति, फलं पतति, वृक्ष वृक्षाणो न न अत्र उच्चारणार्थम् उच्चारणं कथम्? उच्चारणम् अत्र प्राणः प्राणो इति अस्ति, प्राणदः प्राणः इति वक्तुं शक्यते उच्चारणं, परन्तु शीघ्रम् उच्चारयामश्चेत् प्राणः प्राणो इति भवति खलु। नमस्ते भगिनि, इदानीं पूर्वतनश्लोके पकारस्य चेत् पिकः इति उच्यते, विसर्गानन्तरं पकारः आगच्छति चेत् तत्र उच्चारणं कथं श्रूयते? अत्र प्राणः प्राणो खलु, पृथक्तया उच्चारयामश्चेत् पृथक्तया उच्चारणं, द्वयोः शब्दयोः पृथक्तया उच्चारणं भवति चेत् विसर्गः श्रूयते तत्र प्राणदः प्राणः इति, परन्तु शीघ्रम् उच्चारणं भवति चेत् प्राणदः प्राणो इति श्रूयते खलु। तस्य उच्चारणस्य नाम किम्? शब्दस्य नाम किं? शब्दः श्रूयते हप् हप् प्राण इति, प्राणः प्राण, ईशानः प्राण, प्राणः प्राण, वर्णः कः तत्र? वर्णः कः? एतत् प्रथमवर्गे पठितं पूर्वं, सर्वत्र संस्कृतभारत्यां सर्वत्र प्रथमवर्गे पाठनं भवति। वर्णाः कति वर्णाः कति सन्ति संस्कृते? त्रिंशति, कति स्वराः सन्ति? दश। के के सन्ति वदतु, स्वरोच्चारणं करो। उच्चैः वदतु, राजश्री भगिनी वदतु। अनन्तरं तादेव लु, अनन्तरं लु अ आ इ उ इ इ उ उ ऋ ए ए ओ ए ए ए ऐ ए ऐ ओ औ अम अह अम अह इति अनुस्वार तथा विसर्गः, ऐ औ तावत्पर्यन्तं स्वरवर्णाः सन्ति, अनन्तरं विसर्गः अनुस्वारः, अनन्तरं विसर्गः, अनन्तरं व्यञ्जनानि कति? त्रिंशत्,
अनन्तरं वर्गीयव्यञ्जनानि कवर्गः चवर्गः टवर्गः तवर्गः पवर्गः अनन्तरं अवर्गीयव्यञ्जनानि इदानीं त्रयोदशस्वराः त्रयोत्रिंशत् व्यञ्जनानि एते शब्दाः सन्ति वर्णाः त्रिविंशति त्रिविंशति त्रिशत् त्रयस्त्रिंशत् त्रिंशत् त्रिंशत् वर्णव्यञ्जनानि सन्ति अनन्तरम् एतानि अक्षराणि विहाय अक्षराणि इत्युक्ते शब्द एव सौण्ड् शब्दः प्रत्येकम् अक्षरस्य शब्दः विलक्षणशब्दः भवति एतानि अक्षराणि विहाय एतानि अक्षराणि महेश्वरसूत्रेषु पठितानि खलु महेश्वरसूत्रेषु अकारादनन्तरं औकारपर्यन्तम् ऐ औ अनन्तरं ककारादारभ्य हकारपर्यन्तं सर्वेषां गणना महेश्वरसूत्रेषु भवति पठनं भवति परन्तु एतानि विहाय एतानि अक्षराणि विहाय अन्यानि अक्षराणि शब्दाः सन्ति ये यथा अनुस्वारः निसर्गः अनन्तरं अव्यय अव्ययन शब्दः जुह्वामूलीय तथा उपध्मानीय मूर्धन्य मूर्धन्य न मूर्धन्य कथं भवति शब्दः मूर्धन्य इति वर्गः एकः वर्गः क्लासिफिकेशन् परन्तु आक्चुवल् सौण्ड् एकः अनुस्वारस्य सौण्ड् अस्ति शब्दः अस्ति विसर्गस्य विलक्षण सौण्ड् अस्ति अनन्तरं जुह्वामूलीयस्य सौण्ड् अस्ति उपध्मानीयस्य सौण्ड् शब्दः भिन्न सौण्ड् यथा उदाहरणार्थं जिह्वामूलीयस्य सौण्ड् कथं भवति काखः काक विसर्गानन्तरं ककारः आगच्छति चेत् विसर्गानन्तरं ककारः आगच्छति चेत् तदा शीघ्रमुच्चारणं भवति चेत् कथं भवति काकः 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 अस्ति अनन्तरं पुनः काकशब्दः वर्तते चेत् काकः काकः इति शीघ्रोच्चारणसमये भवति तथा डिफ्रेण्ट् सौण्ड् ध्यान् विसर्ग इफ् यु प्रनौन्स् देम् सेपरेट्लि लैक् काकः काक इति विसर्गः श्रूयते पृथक् परन्तु शीघ्रम् उच्चारणं भवति चेत् काकः काकः तत्र विसर्गस्य किञ्चित् परिवर्तनं भवति काक इति देट् सौण्ड् इस् काल्ड् जिह्वामूलीय एण्ड् नौ आफ्टर् विसर्ग विसर्गानन्तरं पकारः अथवा फकारः भवति चेत् यथा उच्चारणं परिवर्तनं भवति उच्चारणे परिवर्तनं कथम् उदाहरणार्थम् अत्र अस्ति प्राणदः अनन्तरं प्राणः अस्ति यदा पृथक् उच्चारणं पृथक् मीन्स् भिन्नभिन्न उच्चारणं भवति चेत् शब्दयोः प्राणः इति विसर्गस्य श्रवणं भवति अनन्तरं पुनः प्राणः इति उच्चारणं भवति परन्तु शीघ्रोच्चारणं शीघ्रम् उच्चारणं भवति चेत् कथं श्रूयते शब्दः प्राणः इति किञ्चित् भिन्नं भवति उच्चारणम् अथवा श्रवणं धप्राण धकारस्य इदानीं किमपि परिवर्तनं भवति परन्तु
परिवर्तनं न भवति, दकारस्य परिवर्तनं न भवति उच्चारणे, परन्तु विसर्गस्य परिवर्तनं भवति. किमर्थम्? अनन्तरं पकारः अस्ति कारणात्. धप् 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 प्राण इति भवति. सो दिस् सौण्ड् चेञ्ज् इन् विसर्ग सौण्ड् इस् काल्ड् उपध्वानीय. उपध्वानीय उपध्मानीय. Is it like hidden? Hidden? Hmm? Meaning is hidden? Not hidden. Upadhmani is like, it is coming through your lips, but in a different sound. Okay. Dhamanam ityukte kim? Dhamanam. Dhavanam. Dhamanam. Dhavanam eva. No, no. Dhavanam na. Dhamati. Sound. Dhamati means blowing. Blowing. शङ्कं दद्मौ पृथक् दद्मौ धमति इति. धमति मीन्स् ब्लोयिङ्ग्. सो हियर् वेन् वी से लैक् आफ्टर् विसर्ग पकार आर् फकार कम्स् प आर् फ देन् दट् ब्लोयिङ्ग् सौण्ड् कम्स् थ्रू अवर् माौत् थ्रू अवर् लिप्स् लैक् प्राण प्राण दट् इस् ब्लोयिङ्ग् prana. So that's why it is called upadhmaniya sound. Upa why is it upa? Means similar, means very close to blowing. Upadhmani, close to blowing sound. Imagine. So that I just want to highlight this uchcharana. Ishana prana tha prano jeshtha shrestha prajapatihi vidai atrapi upadhmani श्रेष्ठ प्रजापतिः. हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः इति पूर्वोत्तनवर्गे समाप्तम्. इदानीम् अग्रे मेधावी विक्रमक्रमा अनुत्तमो युरादर्श कृतज्ञ कृतिरात्मवान्. ईश्वरः अर्थः पठामात्र सर्वेश्वरः. इदानीम् आदौ किं पदच्छेदनं कथम् अत्र दत्तमस्ति, पठतु भगिनि. ईश्वरः ईश्वरः विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमः दुरादर्शः कृतज्ञः कृतिरात्मवान्. कति नामानि सन्ति अत्र? एकं द्वि चतुर् पञ्च षट् द्वादश सप्त द्वादश एकादश एकादशनामानि अस्मिन् श्लोके. सो ईश्वरः इति कथमुच्यते? पूर्वमपि आसीत् ईश्वरः इति, तत्र ईश्वर इति स्वामी इति अर्थः आसीत्. पुनः इति पुनरावर्तनं भवति अत्र ईश्वरशब्दस्य नाम नाम्नः पुनः. अत्र अर्थः भिन्नः कर्तुं शक्यते अत्र ईश्वरः. तत्र स्वामी इति आसीत् अत्र सर्वशक्तिमत्तया ईश्वरः, सर्वशक्तिमान् अस्ति इति ईश्वरः, ईशते इति ईश्वरः इति अर्थीकर्तुं शक्यते. अन्यथा अन्यत्र भाष्ये ईहि इति ई इति लक्ष्मीशब्दस्य लक्ष्मीशब्दवाचक
इ इति शक्तिस्वरूपं वा इ शब्दम् इत्युक्ते इ लक्ष्मीस्वरूपमेव लक्ष्मी एव लक्ष्मी इति मेदिनीकोशे दत्तमस्ति मेदिनी इति अमरकोश इति यथा अस्ति तथैव मेदिनीकोश इति अन्यः कोशः तत्र इ इत्युक्ते लक्ष्मी एव ईश्वरः ईं लक्ष्मीं श्वयति इत्युक्ते गच्छति लक्ष्मीं गच्छति अथवा लक्ष्मीं सन्तोषं जनयति इति ईश्वरः लक्ष्मी इत्युक्ते किं सम्पत् एव भक्तानाम् ईम् अथवा सम्पदं ददाति र र इत्युक्ते रा इति धातोः निष्पन्नं पदम् इति अपि निष्पत्तिः भवति रा इत्युक्ते दानं राति राति इत्युक्ते दानं करोति ददाति इति ईं सम्पदम् अथवा सुखं ददाति राति इत्युक्ते ददाति ईं ईं राति सः ईश्वरः ई प्लस् श प्लस् रट् ईं सम्पदं श इत्युक्ते शम् शम् इत्युक्ते किं सुखम् सुखम् अनन्तरं व अपि अस्ति वम् इत्युक्ते ज्ञानं ज्ञानं सम्पदं सुखं राति ददाति इति ईश्वरः इति अत्र शब्दविश्लेषणं भवति विक्रमी विक्रमः अस्य अस्ति इति विक्रमी विक्रमः शौर्यं तद्योगात् विक्रमी शौर्यम् अस्य अस्ति इति विक्रमी विक्रमः अस्य अस्ति इति विक्रमी अनन्तरं पुल्लिङ्गमहोदय विक्रमी हा पुल्लिङ्ग योगी अस्ति तथा योगिन् नकारान्तशब्दः पुल्लिङ्गशब्दः विक्रमी पराक्रमी पराक्रमी धनुः अस्य अस्ति इति धन्वी अग्रिमं नाम धन्वी पुनः नकारान्तशब्दः धनुः अस्य अस्ति इति धन्वी अत्र किञ्चित् व्याकरणशास्त्रम् अस्ति अत्र व्रीह्यादित्वाद् इनि प्रत्ययः अत्र इनि प्रत्ययः कृतमस्ति धनु अनन्तरम् इनि धन्वी भवति धनुः प्रसिद्धं तस्य धनुः भगवतः धनुः रामशस्त्रभृतामहं रामस्य धनुषः नाम किं कोदण्डरामः विष्णोः धनुः धनुषः नाम किम् शार्ङ्गधन्वागदाधरः अर्जुन तत्र रेफः उच्यते कुत्र रेफः अस्ति रेफ उच्यते उच्चारणं भवेत् शार्ङ्ग शार्ङ्ग पुनः तत् कन्फ्यूजन् तत्र भ्रमः भवति एवम् उच्यते शार् अनन्तरं
पीनाकपाणि शिवः शिवस्य धनस्य नाम पिनाकिनी पिनाक पिनाक पिनाकपाणि पिनाकमि सर्पम् सर्पं न धनस्य धनुः धनुषः नाम धनुषः नाम पिनाक ग नास्ति पिनाक पिनाक अनन्तरं धनुः धन्वी अनन्तरं मेधावी मेधावी सरस्वती बुद्धिमान् मेधा बहुग्रन्थधारणसामर्थ्यं सामर्थ्यं यः सा मयि मेधा इत्युक्ते बहुग्रन्थधारणसामर्थ्यम् इति अर्थः सा मेधा यस्य अस्ति इति सः मेधावी अत्र मेधावी इति विनिप्रत्ययः आदौ इनिप्रत्ययः आसीत् तत्र धनु प्लस् एक्स्पर्ट् अत्र विनिप्रत्ययः इति विनि इति तद्धितप्रत्ययः विनिः यथा मायाविनी भवति खलु मायाविनि तथा विनिप्रत्ययः मेधा अस्य अस्ति इति मेधावी अनन्तरं विक्रमः मेधावी विक्रमः विक्रमः कः कथं विक्रमः विचक्रमे क्रामति विचक्रमे सर्वं विश्वं तेन विचक्रमे विचक्रमे व्याप्तं सर्वत्र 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 गतः विशेषतः वामनरूपे सर्वत्र व्याप्तः विचक्रमे इति विक्रमः तस्य नाम यथा अत्र अन्यथा अपि विश्लेषणं कृतमस्ति विक्रम विक्रम इति पदद्वयमत्र समासः विक्रमः वि प्लस् क्रम वि अत्र पक्षि विहागः इति पक्षिः पक्षी विना इत्युक्ते विना इत्युक्ते पक्षिणा विना इति तृतीया विभक्ति विना पक्षिणा क्रामति गच्छति इति विक्रमः इति समस्तपदम् इति दर्शितमस्ति समस्तपदम् यथा रथेन गच्छति रथक्रम रथेन गच्छति रथगः इति उच्यते रथगः रथ रथग रथेन गच्छति रथगः रथेन क्रामति रथक्रमः इति अपि वक्तुं शक्यते रथक्रमः दिनक्रमः दिने गच्छति दिनं करोति इति दिनकरः अत्र गच्छति अत्र क्रामति इत्युक्ते ट्रावेल् गच्छति अनन्तरम् अग्रिमपदं क्रमः मेधावी विक्रमक्रमः अत्र किं जातम् अत्र पुनः विक्रमक्रमः उच्चारणं वर्णः कः अत्र विक्रमक्रमः निसर्गानन्तरं ककारः भवति अत्र उपद्मानीय कदा भवति विसर्गानन्तरं पकारः अथवा फकारः भवति चेत् इदानीं विसर्गानन्तरं ककारः अथवा खकारः भवति चेत् जिह्वामूलीयः जिह्वामूलीय
जुह्वामूले कथम् अक्क इति कुतः आगच्छति शब्दः? जुह्वामूलात् आगच्छति, जुह्वामूलम् अस्ति ततः आगच्छति शब्दः अक्क अक्क. क्रमः क्रमः इत्युच्यते किम् अत्र? क्रमणात् क्रमहेतुत्वाद् वा क्रमः, क्रमणं करोति इति. क्रमण इत्युक्ते किं? गच्छति अथवा शीघ्रं गच्छति, क्रमणं करोति. क्रमणम् इत्युक्ते गमनं वा? गमनं धावनं जम्पिङ्ग् मिलक् किमपि तत्र अर्थः भवितुं शक्यते. तथा यथा अस्माकं मतिः भवति तथा अयं च अयं सर्वत्र क्रमते सर्वत्र कूर्दनं सर्वत्र गच्छति इति अर्थः भवति चेत् क्रमः इति. डिफरेन्स् बिट्वीन् एकनिमिषं किम् एतत् अत्र अत्र प्रायः कृ एव यदि यथा अत्र अस्ति किञ्चित् अत्र पृच्छतु. क्रमण एव दत्तमस्ति. तत्र पूर्णम् अत्र मुद्रणं न भवति. एकं पश्यामि तत्र शब्दः अस्ति के अस्ति किम् इति पश्यामः. एतद् पदमेव तत् अक्षरमेव तत् अस्ति. श्रीकुमार भगिनी का मिलित्वा नास्ति, तत् अन्य रूपेण लिखितमस्ति. तत् तदेव रकारं तदेव रकारम् क्रान्ते विष्णुम् इति तत्रापि तदेव अस्ति. क्र इति शब्दः न प्राप्तः. क्र एव तत् अविद्यमान उत्तमो अनन्तरं किं क्रमः? अनुत्तमो दुराधर्षः कृतज्ञकृतिरात्मवान्. अनुत्तमः अविद्यमान उत्तम यस्मात् सः अयमेव सर्वेषु उत्तमः इति अर्थः. अनुत्तमः अनु उपसर्ग महोदय न न उपसर्ग न न उत्तमः न प्लस् उत्तमः न प्लस् उत्तम किं भवति? अनुत्तम. अथवा अ प्लस् अनुत्तम. अ इत्युक्ते किं कुत्र तत्र? उदाहरणार्थं सुन्दरं नास्ति इति कथं वदामः? अनु इत्युक्ते उपसर्ग उपसर्ग नास्ति अत्र. अत्र समस्तपदं भवति. असुन्दरः संयुज्ये यथा अविद्यमान अत्रैव विपरीतार्थं
विद्यमान न विद्यमाने अविद्यमान कथम अविद्यमान कथम भवति तत्र समस्तपदं भवति नञ् समासः अस्ति तत्र अविद्यमान इत्युक्ते किं विपरीतार्थः विद्यमान न अस्ति इति अविद्यमान तथैव अत्र उत्तमः न विद्यमान अस्ति इति न विद्यमान इत्युक्ते वर्तते वर्तते तस्य विरुद्ध अविद्यमान न वर्तते न वर्तते अत्र अनुत्तमः अपि तथैव उत्तमः न अस्ति उत्तमः न उत्तमः इति अनुत्तमः रागम् अनुरागम् इति वदन्ति खलु महोदय तत्रापि अनुपदं न तत् अनु तत्र अनु तत्र उपसर्ग एव तत्र तु अनुगच्छति अनुगच्छति आगमनम् तद्भिन्नम् अस्ति अत्र केवलं नकारः एव नकारस्य अनुवर्तते अनुवर्तते तत्रापि उपसर्ग एव उपसर्ग अत्र भिन्नम् अत्र उपसर्ग नास्ति एतत् समस्तपदं समासपदे अत्र विपरीतार्थ विपरीतार्थ अस्ति वा अनुत्तम समस्तपदं महोदय आ प्लस् न प्लस् उत्तम न न अत्र किं भवति यथा उदाहरणार्थं पश्यतु अत्र उत्तम अत्र अत्र धर्म अपि अस्ति पश्यतु धर्म अनयोर्मध्ये न इति योजयामस्ते चेत् न उत्तम इति अत्र किं भवति न उत्तम न धर्म इदानीं प्रमुखपदं तु अत्र अस्ति खलु उत्तम अनन्तरं धर्म उत्तरपदम् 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 इति अनन्तरम् आगच्छति समस्तपदे उत्तरपदम् अस्ति अत्र उत्तम इति उत्तरपदं धर्म इति उत्तरपदम् उत्तरपदस्य आरम्भः स्वरः भवति चेत् तत्र अन भवति अत्र केवलम् अ उत्तरपदस्य प्रथमाक्षरं व्यञ्जनमस्ति चेत् केवलम् अ उदाहरणार्थम् अन्यदुदाहरणं कथम् अधर्मः अविद्यमान एतत् सर्वं व्यञ्जनात् आरम्भः भवति अनन्तरं स्वराक्षरं कुत्र आदौ भवति अनादरः अनादरः स उत्तमः यस्मात् सः अविद्यमानः उत्तमः यस्मात् अविद्यमानः न वर्तते उत्तमः यस्मात् सः अविद्यमानः अनुत्तमः अनुपमः इति अनुत्तमः इत्युक्ते किम् अस्य समः एव कोऽपि नास्ति उत्तमः तु दूरविषयः अस्य समः एव कोऽपि नास्ति अनन्तरं दुरादर्शः तत्र एक श्लोकः एक स्तोत्रं स्मरणे आगच्छति उत्तमेव दुरादर्शः न न उत्तमसमयविषये स्मरणे आगच्छति किं लक्ष्मीकान्तसमन्ततोऽपि कलयन् नैवेषु तुस्ते समम् पश्याम् उत्तमवस्तु दूरतरतोपास्तुं रसो रसोयुष्टमः इति नरसिंहनखस्तुतिः तस्मिन् मध्वाचार्येण
कृतं स्तोत्रं तस्मिन् लक्ष्मीकान्तसमन्ततोऽपि कलयन् हे लक्ष्मीकान्त समन्ततः मीन्स् सर्वत्र आसमन्तात् कलयन् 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 मीन्स् सर्वत्र दृष्ट्वा सर्वत्र इत्युक्ते किं सर्वेषु शास्त्रेषु पुराणेषु वेदेषु सर्वत्र कलयन् सम्यक् तेषां विश्लेषणं कृत्वा नैव ईशितुस्ते समं नैव ईशितुः ते समं तव ईशितुः तव स्वामित्वस्य समः एव कोऽपि न प्राप्तः समं केवलं पुरुष इति न समं वस्तु एव न ईशितुः समम् नैवेषु तुस्ते समं पश्यामि उत्तमवस्तु दूरतरतः पश्यामि उत्तमवस्तु दूरतरतः यथा उदाहरणं तत्र उपमा पश्यामि उत्तमवस्तु दूरतरतो अपास्तं रसो युष्टमः यथा अष्टमरसः इति न साध्यमेव अष्टमरसः इति न श्रूयते न केनापि ज्ञायते मनसि अपि न आगच्छति कथं कति रसाः सन्ति नवरसाः भवेयुः परन्तु सामान्यतः षड् रसः इति प्रख्यातः यथा कटु तिक्त आदाय शान्तरस इति भिन्नं कटु तिक्तादिपूर्वकरसाः षड् रसाः इति प्रख्याताः नवरसाः तत्तु भिन्नं भावप्रकटने नवरसाः सन्ति आमां समीचीनं तत्र षड् रसाः इति प्रख्याताः सर्वत्र इदानीं सप्तरसः इति श्रूयते किं न सम्भवः नास्ति सप्तरसः इदानीं सप्तरसः नास्ति चेत् अष्टरसः न भवति सम्यक् सम्यक् भगिनि तथैव सप्तरसः एव नास्ति चेत् अष्टरस अष्टमरसस्य तत्तु भिन्नं भावप्रकटने अस्मिन् श्लोके तस्य प्रसक्तिः नास्ति अत्र षड्रसम् षड्रसः प्रख्यातः सप्तमरसस्य प्रसक्तिः एव नास्ति तत्र तथा तदा अष्टमरसस्य का कथा इति समः एव नास्ति इदानीम् उत्तम उत्तम तु कुतः आगच्छति दुराधर्षः दैत्यादिभिः धर्षयितुं न शक्यते इति दुराधर्षः धर्ष इत्युक्ते निवारयितुं न शक्यम् राक्षसैः राक्षसादिभिः दुष्टैः दुष्टादिभिः आदिभिः धर्षयितुं निवारयितुं युद्धं कर्तुं घर्षणं कर्तुं न शक्यते न शक्यत इति दुराधर्षः